सर्वेभ्यो भारतवासिभ्यो भारतवासिनीभ्यो बालेभ्य बालाभ्य सर्वेभ्य सर्वाभ्यश्चैव ज्येष्ठानां कृते नमो नमः। ये अनुजाः सन्ति, ये बालकाः शिशवः सन्ति, तेषां कृते शुभाशिषः। भारतवर्षं बहु गुणैः विभूषितः, बहु दार्शनिकतत्त्वैः संशोभितः, नीतिनयशास्त्रैः एव प्रामाणिकतत्त्वानि यः देशः सम्प्रेषयति सूचयति सः भारतदेशः। अस्याः प्रकृतिः अनुपमा, पर्वताः अनन्याः, नद्यः अनेकाः, बहुजलैः परिपूर्णा, यतो हि ताः हिमालयात् एव समागताः। भारतवर्षं पृथिव्यां बहु महत्त्वं धारयति। अस्य देशस्य दार्शनिकचिन्ताधारा सर्वोपरि वर्तते। भौतिकशास्त्रं यदेव पूर्वं महासुरिभिः कथितं तदपि अनुपमम्। साहित्यम् अनन्यम्। एवं नास्ति भारतवर्षे यदेव बहु सुन्दरं नास्ति। अत्र पण्डिताः विदुष्याः बहु कुशलकर्मकराः गवेषकाः धुरन्धराः चिकित्सकाः गवेषणाकार्ये निरताः जनाः छात्राः सर्वकारेभ्यः धनं लब्ध्वा एव शोधकर्मसु निरताः, विभिन्नक्षेत्रेषु शोधकर्मसु निरताः लोकाः छात्राः ये भवन्तु नाम समुचितम् आयोः अनुसारं तदपि भवति। भारतवर्षम् अपूर्वं वर्तते। यदि भारतवर्षम् अपूर्वं वर्तते, यदि न्यायविधानम् अपूर्वं, जनाः एव अपूर्वाः, प्रकृतिः अनुपमाः, शिक्षाव्यवस्था बहु उच्चकोटिरा, यदि सर्वं भारतवर्षे अपूर्वं वर्तते, तदा ईदृशं भारतवर्षं कथं एव बह्यागतैः विदेशकैः एव शासितम् अभवत्? अत्र प्रश्नः भवति। उत्तरं तु एव अस्माकं समत्वदर्शनस्य कारणम्, अस्माकं स्वार्थदर्शनस्य कारणम्, अस्माकम् अज्ञानतायाः कारणम्, अस्माकम् आत्मनिर्भरशीलज्ञानस्य अभावः एव अभवत्। यस्मात् कारणात् भारतम् ईदृशम् अभवत्। भारतं कथं वर्तते तदपि एवं कथयितुं न शक्यते। बहु विचित्रपूर्णं भारतवर्षं, विज्ञानपूर्णं भारतवर्षं, साहित्यपूर्णं भारतवर्षं, वैदिकज्ञाने उन्नतं भारतवर्षं, रामायणेन सुसंस्कृतं, महाभारतैः एव सुमार्जितं, धर्मस्य जयः धर्मस्य पापम्, अनेकानि वाक्यानि, सत्यं वद धर्मचर
उपनिषदः वाक्यानि अनेकानि वाक्यानि सन्ति यानि एव मनुष्यजीवनं पूर्णयन्ति। अतः मनुष्यजीवनं सर्वोपरि वर्तते। अत्र भारतस्य ज्ञानविज्ञानम् एव भारतस्य कवयः, भारतस्य ऋषयः, भारतस्य साधकाः, भारतस्य वैज्ञानिकाः, भारतस्य उन्नतः राजनीतिज्ञाः, शिक्षाविदः सर्वे सर्वाश्चैव अत्र उत्तरदायिनः सन्ति। याभिः एव भारतवर्षं समुन्नतं जातं। यदि ईदृशं अस्ति भारतवर्षं, तदा भारतवर्षे किमर्थम् एव अन्या अनुपयुक्ता संस्कृतिः कदाचित् जायते, यस्य कारणम् एव यदि अन्वेषणं क्रियते वयम् अपि असमर्थाः भवेम, यतोहि वयं तस्मिन् क्षेत्रे न स्मः। अतः तस्मिन् विषये कथनम् अपि अस्माकम् अनुचितं वर्तते। अस्तु एव, भारतवर्षं महत्त्वम् इति सर्वे जानन्ति। सर्वेषु क्षेत्रेषु भारतवर्षम् एव औत्कर्षतां सूचयति, अत्र सन्देहो नास्ति। शक्ति संभृतमस्ति, युक्ति संभृतमस्ति। शक्त्या युक्त्या सर्वनीतिभिः एव सर्वभाविः नीतिभिः एव भारतवर्षं बहुत्तमं वर्तते। भयां रतं भारतवर्षं ज्ञानम् एव प्राप्तुं, ज्ञानस्य प्रयोगम् एव अधिकं कर्तुं जनाः अत्र एव पठन्ति, प्रयोगम् अपि कुर्वन्ति। अत्र सर्वे एव वीराः आसन्, सर्वे ज्ञानविशारदाः आसन्। यदि न भविष्यन् तदा अस्माकं भारतवर्षं पश्चात् एव स्वतन्त्रं न भविष्यत्। अतः भारतवर्षम् अति गौरवं वर्तते। सर्वे जानन्ति अस्माकं यत् ज्ञानम् एव रीतीनां विषये भवति, सर्वाः रीतयः एव भारतवर्षे समुपलभ्यन्ते, नीतयः समुपलभ्यन्ते, रीतयः सर्वाणि एव अत्र समुपलभ्यन्ते। अत्र एव चिन्तनं नास्ति। अस्माकं निष्कामकर्म एव सर्वोपरि वर्तते। निष्कामकर्म करणीयं, ज्ञानपूर्वकं कर्म करणीयं। शंकराचार्य इत्यादिभिः महर्षिभिः ऋषिवरैः यद्यत् कथितं तत् सर्वम् एव अस्माभिः अनुसरणीयम्। अस्माकं कर्म उत्तमं स्यात्, अस्माकं धर्म उत्तमं स्यात्, अस्माकं निष्ठा अपि बहुत्तमा भवतु। भारतवर्षं ज्ञानस्य देशः, साधनायाः देशः। अत्र शक्तेः न्यूनता नास्ति, भक्तेः न्यूनता नास्ति, साधनानाम् एव न्यूनता न एव अत्र अस्ति। अत्र सर्वे एव स्वप्रचेष्टाभिः उपरि गच्छन्तु। भारतवर्षम् अतीव वैभवपूर्णं भवति इति चिन्तयित्वा तस्य विषये अनेकानि लेखानि बहुलेखकैः एव कथितानि सन्ति। सर्वैः पठनीयं, चिन्तनीयम् एव। अस्मिन् प्रसङ्गे अहम् एकां कविताम् अपि प्रस्तौमि। शक्तिसंभृतं युक्तिसंभृतं, शक्तियुक्तिसंभृतं भवतु भारतं। शस्त्रधारकं शास्त्रधारकं, शास्त्रशास्त्रधारकं भवतु भारतं। रीतिसंस्कृतं नीतिसंस्कृतं, रीतिनीतिसंस्कृतं भवतु भारतं। कर्मनैष्ठिकं धर्मनैष्ठिकं, कर्मधर्मनैष्ठिकं भवतु भारतं। भक्तिसाधकं मुक्तिसाधकं, भक्तिमुक्तिसाधकं भवतु भारतं। भवतु भारतं, भवतु भारतं, भवतु भारतं, भवतु भारतं,
भवतु भारतं वन्दे भारतजननी। नमो नमः।